चतुर्मुखमुखाम्बज वनहंसवधूर्मम मनसे रमतां नित्यं सर्वशुक्ला सरस्वती। नमो नमः। मम नाम निरुपमा वारे। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्रीरणवीर परिसरे विद्याशाखा शिक्षाशास्त्री प्रथमवर्षस्य छात्रा अस्मि। मम अनुक्रमाङ्क 100। अहम् इदानीं द्वितीयसत्रार्धस्य प्रथमपत्रं समसामयिकभारतं शिक्षा च प्रथमोन्नतिमध्ये एका बिन्दुः अस्ति। प्राचीनमध्यकालीन भारतीयशिक्षा व्यवस्था अन्तर्गते वैदिकशिक्षाया स्वरूप उद्देश्यानि पाठ्यक्रम शिक्षणविधयः गुरुशिष्यसम्बन्धश्च विषये सम्यक्तया कथयामि। प्रथमतः भारतीयशिक्षा संस्कृत वाङ्मयसाहित्ये वेदानां स्थानं सर्वोपरि वर्तते। भारतीयशिक्षा नाम सनातनीपरम्परा आसीत्। भारते मध्ये 4 वर्णाः अस्ति। ब्राह्मण, क्षत्रिय, वैश्य, शूद्र नामधेय 4 वर्णाः ब्राह्मणः सृष्टा एवं 4 आश्रमाः आसन्। तत् यथा ब्रह्मचर्याश्रम, गृहस्थाश्रम, वानप्रस्थाश्रम, सन्न्यासाश्रम वा यति आश्रम। इदानीम् अहं वैदिककाले विद्या द्विविधा आसीत् इत्यस्मिन् विषये सम्यक्तया वदामि। वैदिककाले विद्या द्विविधा आसीत्। एक पराविद्या, अन्य तु अपराविद्या। पराविद्या इत्युक्ते सामान्यशिक्षा, अपराविद्या इत्युक्ते विशिष्टशिक्षा। सामान्यशिक्षा इत्युक्ते आध्यात्मिकशिक्षा वर्तते। वैदिककाले आध्यात्मिकशिक्षा पारलौकिक तथा मोक्षप्राप्तेः साधनं मन्यते। एतस्य अनुरूप ब्रह्मसत्य जगत् मिथ्या इति उक्ति वर्तते। इत्यस्मिन् क्षेत्रे आध्यात्मिकशिक्षाः भारतीयशिक्षामध्ये अधिक महत्त्वपूर्ण आसीत्। वैदिककाल 1000 इष्टपूर्व आसीत्। वैदिककाल द्विविधः भवति। एक ऋग्वैदिककाल, अन्य उत्तरवैदिककाल। अनन्तरं वैदिककाले वाणिज्यशिक्षा, स्त्रीशिक्षा, व्यावसायिकशिक्षा इत्यस्मिन् विषये वर्णितम् अस्ति। वैदिककाले अस्मिन् शिक्षायाः कार्यक्षेत्रे किमपि रूपेण कार्यकारी भवेत् तस्य उपरि वैदिककाले ज्ञानं प्रदीयते। वैदिककाले 4 वर्णाः कृते ब्राह्मण, क्षत्रिय, वैश्याणां कृते उपनयनसंस्कार, समावर्तनसंस्कार, विद्यारम्भसंस्कारः इति वर्तते। ब्राह्मणां कृते 8 वर्षे, क्षत्रियाणां कृते 10 वर्षे एवं वैश्याणां कृते 12 वर्षे संस्कारः जातम्। एवं प्रकारेण वर्णाः अस्ति। वैदिककाले पाठ्यक्रमः विषये वर्णनम् अस्ति। उच्चशिक्षा पाठ्यचर्या, पराविद्या पाठ्यचर्या,
अपराविद्या पाठ्यचर्या एवं प्रारंभिक शिक्षा पाठ्यचर्या विषये वैदिककाले मध्ये वर्णनं भवति। प्रथमतः उच्चशिक्षा पाठ्यचर्या मध्ये कर्मकाण्ड ब्रह्मविद्या, ज्योतिषशास्त्र, सैनिकशिक्षा, भूगोलशास्त्रं, कृषि, पशुपालन, ब्रह्मविद्या, नक्षत्रविद्या इत्यस्मिन् विषये उच्चशिक्षा पाठ्यचर्या मध्ये वर्णित अस्ति। एवं प्रारम्भिकशिक्षा पाठ्यचर्या मध्ये ज्योतिषशास्त्र, विधिनां, व्याकरण, छन्दशास्त्र, बहु विज्ञान, बहु पुरातन कहानीनां विषये प्रारम्भिकशिक्षाः मध्ये वर्णित अस्ति। एवं प्रकारेण उच्चशिक्षा पाठ्यचर्या एवं प्रारम्भिकशिक्षा पाठ्यचर्या विषये वैदिककाले वर्णिता अस्ति। एवं वैदिककाले गुरुशिष्यः सम्बन्धः विषये अति उत्तमः रूपेण वर्णितः अस्ति। वैदिककाले गुरोः स्वरूपं भवति धियावसु, सत्यजन्मा, सर्वज्ञ वा विश्ववेदा इति अस्ति। वैदिककाले गुरोः गौरवम् अति उत्तमं महत्त्वपूर्णम् आसीत्। गुरोः अध्यापक, उपाध्याय इति नामधेयाः आसन्। वैदिककाले एवं प्रकारेण शिष्यः स्थानं अति उत्तमम् आसीत्। वैदिककाले शिष्यान् गुरुसमीपं गत्वा शिक्षार्जनं, ज्ञानार्जनं प्राप्नुवन्ति स्म। एवं प्रकारेण गुरूणाम् आज्ञापालनं कुर्वन्ति स्म। एवं प्रकारेण गुरुशिष्याणां कृते अति उत्तमं जातं। गुरुशिष्यसम्बन्धम् अतीव महत्त्वम् अस्ति वैदिककाले। एवं डॉक्टर अल्तेकर् महोदय अनुसारे गुरुशिष्यसम्बन्धः पितापुत्रवत् आसीत् इति वर्णितम् अस्ति। वैदिककाले त्रयम् अनुशासनं विषये मध्ये वर्णितः अस्ति। एक अनुशासनम् अस्ति शारीरिक अनुशासनं, माध्यमिक अनुशासनम्, आत्मिक अनुशासनं विषये वर्णितः अस्ति। एवं प्रकारेण वैदिककाले बहवः उद्देश्यानि सन्ति। तन्मध्ये चरित्रनिर्माण, ईश्वरपरायणता, संस्कृते प्रचारप्रसार एवं जीविकोपार्जनं, चित्तवृत्तिनिरोधः इति विषये वर्णनम् अस्ति। एवं प्रकारेण वैदिककाले शिक्षणविधयः भवति अनुकरणविधिः, शास्त्रार्थविधिः, प्रश्नविधिः, कथनमनन निधिध्यासनविधिः, दृष्टान्तविधिः, अभ्यासविधिः, एवं प्रकारेण व्याख्यानविधिः एवं शास्त्रार्थविधिः इत्यस्मिन् विधयः विषये वैदिककाले कार्यक्षेत्रे प्रयोगं भवति। नमो नमः।